शम्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेषजं शन्नो अस्तु द्विपदे शञ्जतुस्पते ओम शांति शांति शांति। ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्वा अच्छतिष्ठद्दशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादश्चामृतं दिवि त्रिपादोद्वहुतैः पुरुषः पादोऽस्येहापवात् पुनः ततो विश्वं यक्रामत् शासनानशने अभि तस्माद् विराट जायत